योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च संस्कृतरसिकाः सद्ग्रन्थभावुकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोः कठोरकृपया अद्य पुनरेकवारम् अस्माभिः आषाढमासे कृष्णपक्षे सप्तम्यां गुरुवासरे एतदनुसारं जुलै मासस्य 17 दिनाङ्के 25-उत्तर-2000तमे वर्षे विद्याभ्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं एतस्य विवेकचूडामणिरिति ग्रन्थस्य वयं मिलित्वा यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। सद्गुरुं नत्वा भगवत्पादः अध्यासनिवारणप्रकरणे अन्ये यदि अस्माकं प्रीतिः नास्ति एवं च कुत्रचित् एकस्मिन् अस्माकं ध्येये लक्ष्ये यदि अस्माकम् एकाग्रता अस्ति चेद् अध्यासनिवारणं मिथ्याज्ञानात् मुक्तिः स्वतः भविष्यति सहजतया भविष्यति इति ते प्रतिपादयन्ति। अन्नादानविसर्गाभ्यामेषन्नास्ति क्रिया मुनेः तदेकनिष्ठया नित्यं स्वाध्यासापनयं कुरु। प्रबुद्धपुरुषः जागृतः भवति। पञ्चकोशाः सन्ति। तत्र प्रथमः कोशः अस्ति अन्नमयकोशः। यदि अन्नमयकोशे प्रीतिः अस्ति चेत् प्राणमयकोशे प्रवेशः न भवति वा प्राणमयकोशस्य अनुभूतिः न भविष्यति। यदि प्राणमयकोशे एव स्थितिरस्ति चेत् मनोमयकोशं प्रति यात्रा न भविष्यति। मनोमयकोशे एव स्थितिर्भविष्यति चेत् विज्ञानमयकोशः कः इत्यस्य परिचयः न भविष्यति। एवं च तत्रैव यदि स्थीयते विज्ञानमयकोशे तर्हि कोऽयम् आनन्दमयकोशः। एवं च परमात्मा आनन्दमयकोशात् अपि उपरि अस्ति। एवं च विशिष्टः अस्ति। तस्य यः अनुभवः कर्तव्यः अस्ति सः न भवति। अतः योगिनः यात्रां कुर्वन्ति एकस्मिन् स्थाने स्थिराः न भवन्ति। तर्हि अन्नं तु प्रथमं सोपानमस्ति। प्रथमे सोपाने एव
यदि अस्माकं स्थितिः भविष्यति चेद् अन्येषु सोपानेषु यात्रा न भविष्यति। अतः अत्र केवलम् अन्नस्यैव उल्लेखः कृतः, तेनाधारेण अग्रिमाणां कोशानामपि अत्र अर्थग्रहणम् अस्माभिः कर्तुं शक्यते। किन्तु भोजने रुचिः नास्ति। ऋषीणां मुनीनां प्रायः भजने रुचिः भवति, भोजने रुचिर्न भवति। एवञ्च महापुरुषैः प्रायः स्वजीवनस्य एकं लक्ष्यं साधितं भवति, एकं ध्येयवाक्यं तैः निश्चितं कृतं भवति। अतः ते तत्रैव प्रवृत्ताः भवन्ति वा तदर्थमेव कर्माणि कुर्वन्ति। सर्वासु योनिषु भोजनविषये परमात्मा चिन्तां करोति, स एव योगक्षेमं वहति। अतः अन्नग्रहणं तु एकः सामान्यः विषयः अस्ति। यदुत्तरदायित्वं परमात्मना स्वीकृतं वर्तते तस्मिन् किमर्थं चिन्ता कर्तव्या? सः करोति, सः विश्वम्भरः अस्ति, अतः सः सर्वं कर्तुं शक्नोति। अस्माभिस्तु एकं लक्ष्यं निर्धारणीयं भवति, एकं ध्येयं सार्थकं करणीयं भवति। अतः अत्र तदर्थं काचित् यात्रा कर्तव्या इति प्रोक्तं वर्तते। महापुरुषाः प्रायः अहङ्काररहिताः, ममतारहिताः भवन्ति। यस्य जीवने अहङ्कारः नास्ति, ममता नास्ति, स एव स्वस्य जीवनस्य किमपि लक्ष्यं साधयितुं शक्नोति। तल्लक्ष्यं यदि पारमार्थिकम् अस्ति चेत्, सांसारिकं लक्ष्यं तु लक्ष्यं न भवति। पारमार्थिकं लक्ष्यं यदि अस्ति चेत् तल्लक्ष्यम् अस्माभिः साधनीयं चेत् तदर्थं तु अहंता ममता रहितं जीवनं भवति। तादृशी अवस्था अपि भगवत्कृपया कदाचित् पुरुषार्थेन, साधनया, उपासनया, ज्ञानेन, महापुरुषाणां कृपाकटाक्षेण कदाचित् एतादृशी स्थितिरागच्छति। किन्तु ते प्रायः चिन्तनशीलाः भवन्ति, एवञ्च विचरणं कुर्वाणाः भवन्ति। एकस्मिन् स्थाने ते न तिष्ठन्ति, किन्तु एतेषु दिवसेषु, एतेषु मासेषु प्रायः एकस्मिन् स्थाने एव ते भवन्ति। कारणं चातुर्मासः, एतेषु 4 मासेषु यतीनां मुनीनामपि विचरणं न भवति। कारणम् एकमेव प्रधानतया प्रदत्तं, यद् उद्बीजाया योनिः वर्तते तस्यै न्यायः देयः वर्तते। अतः ते न परिभ्रमन्ति। वर्षाकाले एकस्मिन् स्थाने स्थित्वा विद्याग्रहणं कर्तव्यमस्ति, शास्त्राध्ययनं कर्तव्यमस्ति। कश्चित् सद्ग्रन्थः पठनीयः, पाठनीयः वा भवति। तर्हि भगवत्पादैः अत्र उक्तम्, अन्नादानविसर्गाभ्याम् ईशन् नास्ति क्रिया मुनेः। ईशन् नास्ति, स्वल्पापि एका क्रिया नास्ति। अन्नविषये लघ्वी अपि क्रिया नास्ति। पदार्थानाम् आनयनं, सामग्रीणां संकलनं, पुनः तदर्थं पुरुषार्थः, तत्रापि स्वादग्रहणं, पचनं, मार्जनं यदि अस्माभिः विचार्यते चेत् अन्नस्य पृष्ठेव अस्माभिः महान् कालः व्यतीतः भवति। एकस्य अन्नस्य त्यागेन अधिकः समयः यदि कुत्रचित् अन्यत्र देयः भवति चेत् दातुं शक्यते। वर्तमानकाले तु अन्नविषये अन्येषां जनानां नियुक्तिः अस्माभिः क्रियते इति कृत्वा सामग्रीसङ्कलनमपि ते कुर्वन्ति, स्वच्छतामपि ते कुर्वन्ति। पश्चात् धान्यखननं कर्तव्यमस्ति चेदपि अन्ये कुर्वन्ति इति कृत्वा अस्माभिः विचार्यते, अस्माभिस्तु केवलम् आसने उपविश्य स्थाल्यां यद् भोजनम् आगतं तदस्माभिः भुज्यते। किन्तु तदनन्तरमपि, भोजनानन्तरमपि या एका मानसिकी स्थितिर्भवति, मनसि केचन विचाराः समायान्ति, तत्सर्वम् अन्नाधारेण वर्तते इति कृत्वा अन्नग्रहणं न कर्तव्यम् इति ऋषयः मुनयः चिन्तयन्ति स्म। तर्हि एतदर्थम् अत्र उक्तम्, ईशन् नास्ति क्रिया मुनेः। मुनेः ईषत् अपि क्रिया नास्ति। अन्नग्रहणाय या क्रिया कर्तव्या भवति तदर्थं ऋषीणां मुनीनां क्रिया काचित् न भवति। तदेकनिष्ठया नित्यं ते एकनिष्ठाः भवन्ति।
एकस्मिन् स्थाने स्थिराः भवन्ति एवं च नित्यं तत्र तिष्ठन्ति। परिवर्तनं नास्ति तेषां जीवने, तेषां व्यवहारे एकनिष्ठाः भवन्ति। एवं च नित्यकर्मरूपेण ते कुर्वन्ति। यल्लक्ष्यं निर्धारितमस्ति, यद्ध्येयवाक्यं सुनिश्चितं कृतमस्ति, तेन मार्गेण ते यत्नशीलाः भवन्ति। प्रतिदिनस्य पुरुषार्थः तेषां भवति। एवं प्रकारेण यदि क्रियते चेत् स्वाध्यासापनयं कुरु, मिथ्याज्ञानात् मनुष्यः मुक्तः भवति। अतः कुत्रचित् तरणं कर्तव्यमस्ति चेत् कुत्रचित् एकस्मिन् स्थाने निमज्जनं कर्तव्यं भवति। अध्यात्ममार्गे यः निमग्नः भवति स एव तरति, स एव तरति। तर्हि अयम् एकः महत्त्वपूर्णः सिद्धान्तः ऋषिभिः मुनिभिः प्रदत्तः। संसारसागरः वर्तते, अत्र तु प्रायः सर्वेपि निमग्नाः भवन्ति, निमज्जाः भवन्ति। तर्तुं वा तरितुं कस्य मनसि तादृशः भावः वर्तते, यदहं तर्तुं तरितुं वा इच्छामि संसारसागरात्, तर्हि यः अध्यात्ममार्गे परमार्थकर्मणि परोपकारे यः निमग्नः भवति, निमज्जितः भवति, स एव तरति, स एव तरति। ऋषिभिः मुनिभिः अपि तथैव कृतं वर्तते। परीक्षाकाले यथा छात्राः केवलम् अध्ययनं कुर्वन्ति, कारणं ते जानन्ति यदि इदानीं श्वः प्रश्नपत्रमस्ति, अद्य तु मया पठनीयं भविष्यति चेत् तस्मिन् समये यथा एकाग्रतया ते पठन्ति, तया एकाग्रतया एव ऋषयः मुनयः सम्पूर्णं जीवनं यापयन्ति। वयं तु विचारयामः इदानीं परीक्षा निकटे नास्ति इति कृत्वा परिभ्रमणस्य बहवः अवसराः सन्ति। तद्वत् संसारिणामपि यावत् आध्यात्मिकस्य जीवनस्य प्रारम्भः न भवति तावत् कालपर्यन्तं तु तस्य पार्श्वे बहवः विषयाः भवन्ति। अतः सः तत्र निमग्नः भवति। किन्तु यदा ज्ञानं भवति, यद् मानवदेहः तु अध्यात्ममार्गे प्रवृत्तिं कर्तुं प्राप्तः वर्तते इति एतादृशं यदा ज्ञानं भवति, पश्चात् सः सावधानः भवति। यथा परीक्षा निकटे आगच्छति चेत् कश्चित् समर्थः छात्रः सावधानः भवति। तर्हि एवं प्रकारेण सावधानेन भाव्यं। कश्चित् वैज्ञानिकः अस्ति, सः वैज्ञानिकः यदा स्वप्रयोगे निमग्नः भवति, सः भोजनं विस्मरति। संस्कृतपरम्परायां बहवः तादृशाः महापुरुषाः सञ्जाताः, यैः स्वकार्यं स्वलक्ष्यं साधितुं वा अन्नादिकं सर्वं त्यक्तं विस्मरन्ति। संस्कृतभाषायाम् एकः प्रसङ्गः वर्तते भामती टीकायाः। तस्याः टीकायाः या कथा वर्तते, सा कथा बहु महत्त्वपूर्णा वर्तते। सः महापुरुषः भोजनं विस्मृतवान् इति न, किन्तु इयं मम भार्या अस्ति एतदपि विस्मृतवान्। मम विवाहः सञ्जातः वर्तते, इयं मम गृहिणी अस्ति, प्रतिदिनम् इयमेव अत्र आगत्य दीपे तैलं पूरयति, एवं च मम लेखनकार्यम् अनवरततया चलति, तस्य श्रेयः एतस्यै वर्तते। एतदपि सः विस्मरति। अन्तकाले यदा सः जानाति यद् अनया मम सेवा कृता अस्ति, तदानीं सः विचारयति एतस्याः बहु महत्त्वपूर्णः त्यागः वर्तते। अतः सः महापुरुषः यत्किमपि वदति तद् लिखति, तस्याः नाम्ना तत् प्रकाशितं करोति। तर्हि सर्वं विस्मृतं, कारणं जीवनस्य एकं लक्ष्यं साधितं। लक्ष्यं साधितम् इति कृत्वा अन्यत् सर्वं विस्मृतम्। अस्माकं स्थितिस्तु सर्वेषु विषयेषु अस्माकं नैपुण्यं वर्तते इति धिया वयं प्रवृत्ताः भवामः, किन्तु लक्ष्यं न साधयामः। लक्ष्यम् एकं भवति, ध्येयवाक्यम् एकं भवति। यः कोऽपि विश्वविद्यालयः भवति तस्य ध्येयवाक्यम् एकं भवति। कारणम् एकं लक्ष्यम् अस्ति, एकं ध्येयवाक्यम् अस्ति चेत् एकाग्रतया तत् साधयितुं पुरुषार्थः कर्तव्यः अस्ति इति ज्ञानं नैरन्तर्येण तिष्ठति।
तर्हि अत्रापि उक्तं तदेकनिष्ठया नित्यं स्वाध्यासापनयं कुरु पश्चात् मिथ्याज्ञानात् त्वं निवृत्तो भव इति भगवत्पादैः एवं प्रकारेण प्रोक्तं वर्तते। अतः तदेकनिष्ठया महापुरुषाः प्रायः तादृशाः भवन्ति यत् जगति तेषां रुचिः न भवति, जगदीशे तेषां रुचिः भवति। एकनिष्ठत्वं वर्तते। यथा नरसिंहमेहता भक्तप्रवरः अस्ति, संसारे सर्वैः प्रताडितः, केनापि न स्वीकृतः तस्मिन् समये। इदानीं सर्वेपि बहु अहोभावपूर्वकं तस्य महापुरुषस्य काव्यानि ते पठन्ति, जीवनं पठन्ति। किमर्थं? तेन एकं लक्ष्यं साधितमस्ति। कः किं वदति एतस्मिन् विषये तेन चिन्ता न कृता। भ्रातृजाया अपि पीडयति, गृहकर्माणि सम्यक् प्रकारेण कर्तुं न शक्नोति, भगवद्भजने सः रतः भवति, निरतः भवति, सदा सर्वदा प्रवृत्तः भवति इति कृत्वा सः सर्वं विस्मरति। तर्हि इदानीम् अस्माभिः तस्य भक्तप्रवरस्य गृहे अन्ये के आसन्, कीदृशा आसन्, केन नाम्ना, तैः किं लक्ष्यं साधितम् एतस्मिन् विषये अस्माकं चर्चा न भवति। किन्तु भक्तप्रवरस्य नरसिंहमेहता महोदयस्य अस्माभिः चर्चा क्रियते। तद्वदन्येपि भक्ताः, अत्र एकस्य भक्तस्य नामग्रहणेन अध्याहारेण अन्येपि भक्ताः स्वीकर्तव्याः। यदि वयं तुकारामविषये, सन्तज्ञानेश्वरविषये यदि वयं पठामः, शृण्मः चेत् ज्ञातुं शक्यते यदि एकनाथस्य जीवनं कीदृशमासीत्, जे कृष्णमूर्तिमहोदयानां जीवनं कीदृशमासीत्। एवं प्रकारेण ये केचन महापुरुषाः समभवन् पूज्यानां दादाजी चरणानां स्मरणं क्रियते चेदपि ज्ञातुं शक्यते यत् तेषां सांसारिकं जीवनं कीदृशमासीत्, परिवारे कीदृशाः सभ्याः, एवं च केन प्रकारेण एतावान् पुरुषार्थः तेन महापुरुषेण साधितः। तर्हि तस्य कारणम् एकमेव, ते विक्षिप्ताः सन्ति, संसारेण पीडिताः सन्ति इति न, किन्तु तैः एकं लक्ष्यं साधितमस्ति, तस्मिन् लक्ष्ये ते प्रवृत्ताः सन्ति, नैरन्तर्येण ते तत्र चलन्ति। विघ्नैः पुनः पुनरपि प्रतिहन्यमाना प्रारब्धमुत्तमजना न परित्यजन्ति। नीतिशतके तत्र राजर्षि भर्तृहरिः कथयति यद् महापुरुषाः प्रायः तादृशं कुर्वन्ति, यत् लक्ष्यं साधितमस्ति तत्रैव ते चलन्ति। तर्हि अत्रापि अयम् एकः शब्दः महत्त्वपूर्णः अत्र वर्तते, तदेकनिष्ठया। यदि एकनिष्ठा अस्ति, एकस्मिन् स्थाने अस्माकं स्थिरत्वमस्ति, तर्हि लक्ष्यं सपदि साधयितुं शक्यते। तदर्थम् एकः आत्मविश्वासः अपेक्षते, तदर्थं कस्यचित् एकस्य कृपाप्रसादः अपेक्षितः वर्तते। एते सर्वेपि महानुभावाः तथा चिन्तयन्ति, कारणं तेषाम् आश्रयस्थानम् एकं भवति। अनन्याश्रयं कुर्वन्ति, अन्याश्रयं न कुर्वन्ति इति कृत्वा ते एकस्मिन् स्थाने स्थिराः सन्ति इति कृत्वा स्थिताः सन्ति। अग्रे यदि अस्माभिः विचार्यते चेत् पुनः भगवत्पादाः कथयन्ति अग्रिमे पद्ये, तत्त्वमस्यादिवाक्योत्थ ब्रह्मात्मैकत्वबोधतः ब्रह्मण्यात्मत्वदार्ढ्याय स्वाध्यासापनयं कुरु। आदौ पदच्छेदः। तत् त्वम् असि आदिवाक्योत्थ ब्रह्मात्म एकत्वबोधतः ब्रह्मणि आत्मत्वदार्ढ्याय स्वाध्यासापनयं कुरु इति पदच्छेदः। संस्कृतवाङ्मये तत्रापि वैदिकवाङ्मये तत्रापि सामवेदस्य महावाक्येन तु यत् ज्ञानं प्रसारितमस्ति, तत्त्वमसि इति महावाक्यं वर्तते वेदस्य। सामवेदस्य इदं महावाक्यमस्ति। यथा ऋग्वेदस्य महावाक्यमस्ति प्रज्ञानं ब्रह्म, यजुर्वेदस्य महावाक्यमस्ति अहं ब्रह्मास्मि, सामवेदस्य महावाक्यमस्ति तत्त्वमसि, अथर्ववेदस्य महावाक्यमस्ति अयमात्मा ब्रह्म। किन्तु एतेषु चतुर्षु वाक्येषु यस्य वाक्यस्य अधिका चर्चा न सर्वाधिका चर्चा यस्य वाक्यस्य संजाता वर्तते तद्वाक्यमस्ति तत्त्वमसि।
अत्र पुनः भगवत्पादैः तदेव स्वीक्रियते। महापुरुषाः अत्र विविधानि मतानि प्रदर्शयन्ति। केचन कथयन्ति अत्र तत्त्वमसि इत्यस्मिन् वाक्ये समासविग्रहे षष्ठी तत्पुरुषः समासः कर्तव्यः। तत्त्वमस्ति, तत्त्वम् असि अर्थात् तस्य त्वम् असि, त्वं तस्य असि, तस्य नाम ईश्वरस्य, त्वम् ईश्वरस्य असि, एतादृशः अर्थः कर्तव्यः। एवं प्रकारेण पदच्छेदः वा समासः कर्तव्यः। केचन कथयन्ति अत्र तत्पदं ब्रह्मणे प्रयुक्तं वर्तते इति कृत्वा त्वं ब्रह्म एव असि, अन्यत्र त्वया यात्रा न कर्तव्या वर्तते, त्वयि एव सर्वं निहितमस्ति, त्वया तदेव ज्ञेयमस्ति, इदमेव तव दायित्वं वर्तते। बाह्यजगति अस्माभिः अधिकः विहारः क्रियते इति कृत्वा अधिका पीडा भवति। कारणं सर्वेपि अस्माकं भावजगत् न जानन्ति इति कृत्वा अस्माभिः पुनः पीडानुभूतिः क्रियते। वयं पीडाम् अनुभवामः। यद् अयं मां सम्यक् प्रकारेण न वेत्ति, अयं मां न जानाति, अयं मां न परिपालयति, यस्मिन् समये आवश्यकता भवति तस्मिन् समये अयम् उपस्थितः न भवति, आवश्यकता भवति तदानीम् उपस्थितिः नास्ति चेत् किं? तर्हि एवं प्रकारेण अस्माभिः विचार्यते। किन्तु अत्र भगवत्पादाः कथयन्ति तत्त्वमसि, त्वं तद् एव असि। अत्र तद् अर्थात् ब्रह्म। ब्रह्म शब्द नपुंसकलिङ्गे, तत् शब्द नपुंसकलिङ्गे रूपं वर्तते। तत्र तत् शब्दस्य नपुंसकलिङ्गे प्रथमा द्वितीया एकवचनं भवति तत्। अत्र भगवत्पादैः उक्तम् इति महावाक्यम्। अनेन महावाक्येन यदुत्पन्नम् एकम् अस्ति ब्रह्म, द्वितीयः अस्ति जीवः। जीवो ब्रह्मैव नापरः, एतदपि प्रसिद्धं वर्तते। भगवत्पादानामेव इदं वचनमस्ति। श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिभिः, परोपकारः पुण्याय पापाय परपीडनम्, एतदपि एकं वाक्यं वर्तते। श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिभिः, ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः, एवमपि उक्तमस्ति। तर्हि अत्रापि भगवत्पादैः प्रोक्तं यद् एकं ब्रह्म एकः जीवः, एतयोः द्वयोः एकत्वमस्ति। भवतु शब्दः एकः नपुंसकलिङ्गे अस्ति, एकः पुल्लिङ्गे अस्ति, किन्तु द्वयोः ऐक्यम् अस्ति। भगवत्पादानाम् एकः एव वादः वर्तते, सः वादः अस्ति अद्वैतवादः। अतः एतयोः द्वयोः ऐक्यं दर्शितम्, अभेदवृत्तिः, अभेदत्वं दर्शितम् इति कृत्वा अद्वैतवादः। द्वैतभावना नास्ति। अहं भिन्नः, तद् ब्रह्मतत्त्वं भिन्नम्, एतद् न अद्वैतम्। द्वैतत्वं नास्ति इति अद्वैत्वं वा अद्वैतः। तर्हि एवं प्रकारेण अद्वैतभावः अत्र दर्शितः। ब्रह्मणि एव आत्मबुद्धिः दृढा कर्तव्या अस्ति। अत्र पुनः एकः अस्माभिः न्यायः स्मर्तव्यः भवति, कीटभ्रमरन्यायः। अत्र वाक्यमस्ति एकं, ब्रह्मण्यात्मत्वदार्ढ्याय, एतद् महत्त्वपूर्णमस्ति। यद् ब्रह्मतत्त्वमस्ति तद् ब्रह्मतत्त्वम् एव त्वम् असि इति तदया दार्ढ्यं कर्तव्यम् अस्ति। दार्ढ्यम् अर्थात् दृढतायाः भावः दार्ढ्यम् इति भवति, दृढतायाः भावः। ग्रन्थिः हृदि न भवति इदमेव वरं, किन्तु यदि ग्रन्थिः रक्षणीया अस्ति चेत् का ग्रन्थिः, कः ग्रन्थिः? तर्हि एकः एव ग्रन्थिः, यत् अहम् एव ब्रह्म अस्मि, तत् त्वमसि इति वाक्येन पुनः भगवत्पादाः कथयन्ति ब्रह्मणि आत्मत्वदार्ढ्याय, ब्रह्मतत्त्वे तव दृढता भवतु, यत् त्वम् एव ब्रह्म असि, त्वम् एव तत् तत्त्वम् असि। यस्य तत्त्वस्य शास्त्रेषु बहुधा प्रचारः कृतः वर्तते, बहुधा विस्तारः कृतः वर्तते, ब्रह्मेति परमात्मेति भगवान् इति शब्द्यते इति धिया एवं प्रकारेण यद् विस्तारितमस्ति तत् त्वया ज्ञेयमस्ति, प्राप्तव्यमस्ति चेत् तदर्थं काचिद् एका दृढता आवश्यकी वर्तते। सूरदासः
अयं महापुरुषः अस्माभिः स्मर्तव्यः भवति। 1,00,000 पद्यानि तेन रचितानि, किन्तु कतिपय पद्यानाम् अस्माभिः अभ्यासः क्रियते, अध्ययनं क्रियते चेत् तत्र पुष्पिकायां 2 भागौ भवतः। एकस्मिन् भागे स्वस्य नाम स्थापयति। यथा यदि एकवारं भवन्तः तत् पद्यं श्रोष्यन्ति कालक्रमेण, दृढैन चरण न केरो भरोसो, तत्र आगच्छति सूर कहा कहे द्विविध अंधरो, तत्र सूर इति नाम स्थापितं सूरदासेन स्व। किन्तु कुत्रचित् स्वनाम्ना सह परमात्मनः नाम अपि स्थापयति। तर्हि महापुरुषाणाम् अस्माकं परम्परायाः एकं कथनमस्ति। तेन तु स्वनाम एव स्थापितमासीत्, किन्तु तत्पद्यं तादृशमासीत् यस्मिन् पद्ये स्वयं परमात्मना स्वभावः निगूहितः इति कृत्वा तत्र आगत्य स्वयं परमात्मना स्वनाम स्थापितं वर्तते। एवमपि पद्यानि तेन रचितानि सन्ति। तेषु पद्येषु तेन प्रकारेण अपि काचित् यात्रा सञ्जाता वर्तते। तर्हि अत्र दार्ढ्येन इति दृढतायाः एकः भावः इति दार्ढ्यम्। दृढता भवति काचित्, ब्रह्मतत्त्वे विश्वासः अस्ति, दृढता अस्ति। यादृशी दृढता आसीत् प्रह्लादस्य। श्रीमद्भागवत महापुराणे 7 स्कन्धे यदि अस्माभिः प्रह्लादचरित्रं पठ्यते चेत् ज्ञातुं शक्यते परमात्मनि तस्य कीदृशी दृढता आसीत्। तस्य पिता विविधान् अत्याचारान् प्रसारयति, किन्तु तथापि सः स्थिरः अस्ति। उत्तमम् उदाहरणम् एतस्मिन् विषये यदि किमपि प्राप्यते चेत् एतदेव वर्तते। अत्र प्रह्लादे तस्य पित्रा एव अत्याचारः कृतः। एतस्य एकं तात्पर्यं भवति, अस्माकं जीवने अत्याचारास्तु ये अस्माकं निकटे भवन्ति ते एव कुर्वन्ति। नान्यथा सः प्रह्लादः तादृश नृपपुत्रः आसीत् यत् तस्य परिचये तु अन्येपि बहवः स्युः, किन्तु केनापि प्रहारः कृतः, केनापि प्रताडितः, केनापि मारितुं प्रयासः कृतः, तादृशम् अस्माभिः न प्राप्यते। हिरण्यकशिपुना एव एतत् कृत्यं कृतं। तर्हि यथा पुनरेकवारं भक्तप्रवरं नरसिंहमेहता महोदयं स्मरामि, निकटे आसन् तैः एव प्रताडितः। भ्रातृजाया एव उक्तवती, अयं किमपि न करोति, केवलं भोजनं करोति। भजने प्रवृत्तिः अस्ति, किन्तु भजनेन भोजनं न भवति। पदार्थानाम् आनयनं तु कर्तव्यं भवति, भोजनस्य सामग्री एतत् सर्वमपि सिद्धं कर्तव्यं भवति। कः करिष्यति? तर्हि प्रह्लादेनापि, किन्तु तत्र भावः एकः एव, ब्रह्मण्यात्मात्वदार्ढ्याय। प्रह्लादस्यापि दृढता आसीत् ब्रह्मणि। यदि तस्य स्थाने अस्माकं स्थितिः भवति चेत् अस्माभिः विचार्यते। किं विचार्यते? यदि पित्रा पृष्टं यदीश्वरः सर्वत्र अस्ति चेत् कस्मात् स्तम्भे न दृश्यते? एतस्मिन् स्तम्भे तव प्रभोः दर्शनं किमर्थं न भवति? सः उक्तवान्, अहं तु कर्तुं शक्नोमि, मम नेत्राभ्यां तु काचित् पीडा नास्ति इति कृत्वा अहं द्रष्टुं शक्नोमि। सः तत्र विराजते, भवता न दृश्यते, भवान् न पश्यति। पश्चात् परमात्मना विचारितं, ओ अयं तु किमपि वैशिष्ट्यम् आदधाति, एतस्मै किमपि करणीयं भविष्यति। पश्चात् परमात्मा नृसिंहरूपेण स्तम्भात् प्रकटितः। किमर्थं स्तम्भात् प्रकटितः? परमात्मा स्तम्भे आसीत् इति कृत्वा प्रकटितः। सा तु सामान्य दृष्टिः वर्तते। यत् परमात्मा स्तम्भे आसीदेव, सर्वत्र भवति तद्वत् स्तम्भे अपि आसीत् इति कृत्वा परमात्मा स्तम्भात् प्रकटितः। किन्तु स्तम्भे आसीत् इति कृत्वा प्रकटितः एवं नास्ति, स्तम्भेऽपि प्रह्लादस्य श्रद्धा आसीत् इति कृत्वा तस्मात् स्तम्भात् ईश्वरः प्रकटितः। श्रद्धा बलवती राजन्। श्रद्धायां बहु शक्तिः वर्तते, आस्थायां बहु शक्तिः वर्तते, किन्तु दृढ़ा श्रद्धा अस्ति, एकस्मिन्नेव स्थाने श्रद्धा अस्ति चेत् सा श्रद्धा पश्चात् अग्रे गत्वा किं किं कार्यं साधयति तस्य कल्पनामपि कर्तुं न शक्यते। एवं प्रकारेण अत्र भगवत्पादैः पुनः एतस्मिन् पद्ये एतदेव प्रोक्तं यत् ब्रह्मण्यात्मत्वदार्ढ्याय स्वाध्यासापनयं कुरु। यदि एकस्मिन् ब्रह्मणि अस्माकं दृढ़ता भविष्यति, दृढ़ता आगमिष्यति
चेदपि मिथ्या ज्ञानं स्वतः एव निवृत्तं भविष्यति। पश्चात् मिथ्या ज्ञानस्य स्थितिः स्थिरा नास्ति, अस्थिरा वर्तते। मिथ्या ज्ञानं स्थिरं नास्ति, अस्थिरमस्ति। किन्तु कुत्रचित् एकस्मिन् स्थाने अस्माकं स्थिरता अस्ति इति मिथ्या ज्ञानं जानाति चेत् गच्छति, किन्तु तद् मिथ्या ज्ञानमपि जानाति यदि एतस्य एकस्मिन् स्थाने स्थिरता नास्ति, दृढा श्रद्धा नास्ति चेदत्र मम बाहुल्यं भविष्यति। किन्तु यदि एकवारम् अस्माभिः विचार्यते, एकवारम् अस्माभिः उच्यते, मिथ्या ज्ञानं प्रति यदि वयं वदामः यद् मम तु एतस्मिन् एकस्मिन् स्थाने मम दृढा भक्तिः वर्तते, मम दृढा आस्था अस्ति, मम दृढा श्रद्धा अस्ति, अहं ब्रह्मणि निरतः अस्मि, भवतु मयि ये केचन प्रहाराः भवन्ति किन्तु तथापि मम दृढता एकस्मिन् स्थाने वर्तते। एतादृशं यदि एकवारम् आत्मविश्वासपूर्वकम् उच्यते चेत् मिथ्या ज्ञानं विचारयति यदत्र इदानीं स्थातुं न शक्यते, मया गन्तव्यं भविष्यति। यथा अन्धकारः भवति किन्तु आत्मविश्वासपूर्वकं यदि पूर्वस्यां दिशि सूर्यस्य उदयः भवति पश्चात् अन्धकारेणापि विचार्यते यदि इदानीम् अत्र स्थातुं न शक्यते, अयं तु आगतः। एवं प्रकारेण यदि भावः अस्माकं हृदि भवति चेत् सर्वं भवति। पश्चात् अस्माभिः किमपि करणीयं न भवति, स्वतः भवति। क्रुधातोः आवश्यकता नास्ति, पश्चात् तत्र भूधातुः आगच्छति। एवं च भूधातुः आगच्छति चेत् तस्य भूधातोः तु स्वयमेव सत्ता वर्तते। वैयाकरणाः वदन्ति भूसत्तायाम् इति। भूधातोः स्वयं सत्ता अस्ति, तेन सत्तायाः आरोपणं कर्तव्यं नास्ति। तर्हि एवं प्रकारेण अत्र पुनः भगवत्पादैः उक्तं यत् स्वाध्यासापनयं कुरु, मिथ्याज्ञानात् निवृत्तो भव, मिथ्याज्ञानं निवारय। एवं प्रकारेण पुनः भगवत्पादैः प्रोक्तं वर्तते। अत्र दार्ढ्याय इति एकः शब्दः विलक्षणः वर्तते। तर्हि अत्र सूक्ष्मानुभूतिः कर्तव्या अस्ति, सावधानेन भाव्यं। यदि सूक्ष्मानुभूतिः कर्तव्या अस्ति चेत् कुत्रचित् एकस्मिन् स्थाने दृढता आवश्यकी वर्तते। अतः अत्र भगवत्पादेन उक्तम्। एवं च तत्र सूरदासेन उक्तं यत् दृढैन चरण न केरो भरोसो। तस्मिन् पद्ये सर्वेपि शब्दाः महत्त्वपूर्णाः, सर्वाण्यपि पदानि महत्त्वपूर्णानि, किन्तु प्रथमः एव शब्दः महत्त्वपूर्णः अस्ति यत् दृढता अस्ति, स्थिरता अस्ति, चाञ्चल्यं नास्ति, एकाग्रता अस्ति, पूर्णविश्वासः अस्ति, प्रपन्नता अस्ति, शरणागतिः अस्ति, समर्पणम् अस्ति, मनः किं कथयति, बुद्धिः कुत्र प्रेरयति तस्य चिन्ता नास्ति। एवं प्रकारेण यदि अस्माकं पूर्णं समर्पणमस्ति चेत् तेन समर्पणेन किं किं भवति इति कल्पनां कर्तुं न शक्यते। अतः उक्तमत्र सूक्ष्मानुभूतिः कर्तव्या अस्ति चेत् कुत्रचित् एकस्मिन् स्थाने दृढः अनुरागः आवश्यकः वर्तते, दृढा भक्तिः। आत्मतत्त्वस्य आध्यात्मिकयात्रायाः इदमेव प्रमाणं वर्तते यद् विचलितता नागच्छति। ये केचन भक्ताः सन्ति तेषां सर्वेषामपि भक्तानां जीवने कष्टं तु आगतं। श्रीमद्भागवत महापुराणस्य नवमस्कन्धस्य अम्बरीषचरित्रम् अस्माभिः स्मर्यते। स्वयं कश्चित् एकः ऋषिः दुर्वासा मुनिः तत्र आगत्य स्वज्ञानप्रभावं दर्शितवान्, किन्तु एतस्य अम्बरीषस्य समर्पणमासीत्, दृढता आसीत्, अतः सः तस्मादपि न बिभेति। सः जानाति अत्र तु मम कल्याणमेव भविष्यति। अतः सः दुर्वासा मुनिः सर्वत्र भ्रमित्वा पुनः अन्ततो गत्वा तत्रैव आगतः यत्र अम्बरीषः स्थितः आसीत्। पीडा तु तेनापि प्राप्ता, नान्यथा सः चक्रवर्ती राजा आसीत्। अस्माभिः विचार्यते मम जीवने सङ्कटानि आगच्छन्ति, तस्मिन् समये चक्रवर्ती नृपः भवति चेत् तस्मिन्नपि आगच्छन्ति स्म सङ्कटानि, किन्तु तेषां विचलितता न आसीत् इति कृत्वा सर्वाण्यपि सङ्कटानि गतानि, प्रेम्णा गतानि, परमात्मना एव दूरीकृतानि। तर्हि अत्र कथनस्य एकमेव तात्पर्यं, सम्पूर्णस्य श्रीमद्भागवतस्य यदि अस्माभिः काचित् यात्रा क्रियते, एवं प्रकारेण विविधानाम् आध्यात्मिकग्रन्थानामपि यदि अस्माभिः यात्रा क्रियते चेत् तत्र ज्ञातुं शक्यते ये केचन परमात्मनः निकटे सन्ति एवमेव निकटे न सन्ति, तेषां दृढः विश्वासः अस्ति इति कृत्वा ते निकटे सन्ति, नान्यथा विकटपरिस्थितौ ते भवन्ति। किन्तु तैः ज्ञातं, स्वीकृतं यद् इदानीं तु अस्माकं सर्वस्वं
अत्रैवास्ति इति कृत्वा ते पुनः जगतः चिन्तां न कुर्वन्ति। सांसारिकाः किं वक्ष्यन्ति एतस्मिन् विषये ते न चिन्तयन्ति, अपि तु दृढेन चरणन केरो भरोसो एतदेव ते। अत्र भवतु भगवत्पादैः प्रायः अयम् एकः लाक्षणिकः ग्रन्थः अस्ति इति कृत्वा अत्र सिद्धान्तपक्षः बहु दृढतया स्थापितः वर्तते। दृष्टान्तपक्षविषये तु सम्पूर्णं संस्कृतं वाङ्मयं वर्तते, तस्मात् अस्माभिः उदाहरणानि स्वीकर्तव्यानि भवन्ति। किन्तु अत्र ये केचन सिद्धान्तपक्षाः निरूपिताः सन्ति ते सिद्धान्तपक्षाः अस्माभिः सिद्धतया स्वीकर्तव्याः भवन्ति। उदाहरणानि तु सन्ति, पुराणस्य तात्पर्यमेव तदेव वर्तते। यदि पाणिनिमुनिः स्वसूत्रं साधयितुम् उदाहरणं प्राप्तुम् इच्छति चेदपि पुराणानि सन्ति। एवं च सिद्धान्तग्रन्थाः ये सन्ति तेषां सर्वेषां सिद्धान्तानां दृष्टान्तपक्षत्वेन अपि विविधानि पुराणानि सन्ति। तर्हि एवं प्रकारेण यदि अस्माभिः दृढतया काचित् यात्रा क्रियते, एवं च जगतः चिन्ता न क्रियते चेत् अयं भावः आगच्छति, एवं च मिथ्याज्ञानस्य नाशः भवति इति भगवत्पादैः प्रोक्तम्। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। एतत् सत्रम् अस्माभिः भगवच्चरणयोः समर्प्यते। द्वाभ्यां श्लोकाभ्यां सत्रमिदं पूर्णं क्रियते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।